श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं अष्टमः सर्गः प्रहस्तादिभिरात्मश्लाघनपूर्वकं रामादिवध प्रतिज्ञानेन रावणसमाश्वासनम्। ततो नीलाम्बुदप्रत्यः प्रहस्तो नाम राक्षसः अब्रवीत् प्राञ्जलिर्वाक्यं शूरसेनापतिस्तथा देवदानवगन्धर्वाः पिशाचपदगोरकाः सर्वे दर्शयितुं शक्याः किं पुनर्मानवौरणे सर्वे प्रमत्ता विश्वस्ता वञ्चिता स्म हनुमता नहि मे जीवतो गच्छेत् जीवंस वनगोचरः सर्वां सागर पर्यन्तां सशैलवनकाननां करोम्यवानरां भूमिम् आज्ञापयतु मां भवान् रक्षां चैव विधास्यामि वानरात् रजनीचरम् नागमिष्यामि ते दुःखं किञ्चित् आत्मा पराधजम् अब्रवीतम् असंक्रुद्धो दुर्मुखो नाम राक्षसः इदं न क्षमणीयं हि सर्वेषां नः प्रदर्शनम् अयं परिभवो भूयः पुरस्यान्तः पुरस्य च श्रीमतो राक्षसेन्द्रस्य वानरेन्द्रप्रदर्शनम् अस्मिन् मुहूर्ते गत्वैको निवर्तिष्यामि वानरान् प्रविष्टान् सागरं भीमम् अम्बरं वास्त्रसातलं ततो ब्रवीत् सुसंक्रुद्धो वत्रद्रंश्रो महाबलः प्रगृह्य परिघं घोरं मांसशोणितदूषितं किं नो हनुमता कार्यं कृपणेन तपस्विना रामे तिष्ठति दुर्धर्षे सुग्रीवेऽपि स लक्ष्मणे अद्य रामं स सुग्रीवं परिघेन स लक्ष्मणम् आगामिष्यामि हत्वैको विक्षोभ्य हरिवाहिनीम् इदं ममापरं वाक्यं शृणु राजन् यदिच्छसि उपायकुशलो ह्येव जयेच्छत्रुनतन्द्रितः कामरूपघरा शूराः सुबीमा भीमदर्शनाः राक्षसानां सहस्राणि राक्षसाधिपनिश्चिताः काकुस्तमुपसङ्गम्य विवृतं मानुषं वपुः सर्वे ह्यसम्भ्रमाः भूत्वा ब्रुवन्तु रघुसत्तमं प्रेषिता भरतेनैव भ्रात्रा तव यवीयसा स हि सेनां समुत्थाप्य क्षिप्रमेवोपयास्यति ततो वयमितस्तूर्णं शूलशक्तिगदाधराः चापबाणासि हस्ताश्च त्वरितस्तत्र यामहे आकाशे गणशस्थित्वा हत्वा तामरिवाहिनीम् अश्म शस्त्रमहावृष्ट्या प्रापयामयमक्षयम् एवं चेदुपसर्पेतामनयं रामलक्ष्मणौ अवश्यमपनीतेन जगतामेव जीवितं कौम्बकर्णिस्ततो वीरो निकुम्भो नाम वीर्यवान् अब्रवीत् परमक्रुद्धो रावणं लोकरावणं सर्वे भवन्तस्तिष्ठन्तु महाराजेन सङ्गताः अहमेको हनिष्यामि राघवं सह लक्ष्मणं सुग्रीवं सहनूमन्तं सर्वांश्चैवात्र वानरान् ततो वज्रहनुर्नाम राक्षसः पर्वतोपमः रुद्धः परिलिहन् सुक्काम् जिह्वया वाक्यमब्रवीत् स्वैरं कुर्वन्तु कार्याणि भवन्तो विगतज्वराः एकोऽहं भक्षयिष्यामि तां सर्वां हरिवाहिनीं स्वस्थाः क्रीडन्तु निश्चिन्ता पिबन्तु मधुवारुणम् अहमेको वदिष्यामि सुग्रीवं सह लक्ष्मणं गाङ्गदं च हनूमन्तं सर्वाश्चैवात्र वानरान्
इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे अष्टमः सर्गः।